श्री हनुमानष्टक वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्विह लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मतसङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु
जानाति को न भुवि संकटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्विह लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि संकटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि संकटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि संकटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्विह लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि संकटमोचनं त्वाम् वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके
व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य देव्ये प्रतात्तु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मतसङ्कटं किमिहि त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां
बद्धां विलोक्य प्रीतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विह लोकमेत्य दिव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि संकटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि संकटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्कृशानौ जानाति को न भुवि संकटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विह लोकमेत्य दिव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति
जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मतसङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्
जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसददिद्रवरे कपीशः
शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर् बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मतसङ्कटं किमिहि यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतरां हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोके व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसददिद्रवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षिथ समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपुनरिपुरं हुतवान् स्पृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर् बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्विहि लोकमेत्य
देव्ये प्रतातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मकं द्राक् जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिहि त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधीतुलस्वीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्